ओम श्री कृष्ण कृष्णभ्योय नमः ओम गुरुभ्योय नमः ओम महागणपति पादम् नमः नमः ओम ऊं कांपिके नमः ओम नव महाशक्ति मूकापिका नमः ॐ नवमःशक्तिरूपिणि मूकाम्बिका नमः ॐ नवमः शक्तिकालिरूपिणि मूकाम्बिका नमः ॐ नवमाणिक्कशक्तिमूकाम्बिका नमः ॐ नवमाणिक्कशक्तिरूपिणि मूकाम्बिका नमः ॐ नवमाणिक्कशक्तिकालीरूपिणि मूकाम्बिका नमः ॐ नवग्रहशक्तिमूकाम्बिका नमः ॐ नवग्रहशक्तिरूपे मूकाम्बिका नमः ॐ नवग्रहशक्तिकालीरूपिणि मूकाम्बिका नमः

ॐ नवनायगिरूपे मूगाम्बिका नमः ॐ नवनायकि कालिरूपिणि मूकाम्बिका नमः ॐ नवनदीय महाशक्तिमूकाम्बिका नमः ॐ नव नदीय महाशक्तिरूपिणि मूकाम्बिका नमः ॐ नव नदीय ळिरूपिणि मूकाम्बिका नमः ॐ नदीयरूपे मूकाम्बिका नमः ॐ नर्मदरूपिणि मूकाम्बिका नमः ॐ नर्मदकालीरूपिणि मूकाम्बिका नमः ॐ नागनारायणमूकाम्बिका नमः नमः ॐ नायणकालिरूपिणि मूकाम्पिका नमः ॐ नवदुर्गा मूकाम्बिका नमः ॐ नवदुर्गारूपिणि मूकाम्पिका नमः ॐ नवदुर्गाकालीरूपिणि मूकाम्बिका नमः यमुत्रा मूकाम्बिका नमः ॐ अवयमुद्रा कालिरूपिणि मूकाम्बिका नमः ॐ अभयमुद्रा कालिरूपिणि मूकाम्बिका नमः ॐ हस्तमुत्रा मूकाम्बिकाय नमः ॐ हस्तमुद्रारूपिणि मूकाम्बिका नमः ॐ हस्तमुकारूपिणि मूकाम्बिका नमः ॐ आदिब्रह्मस्वरूपमूकाम्बिका नमः ॐ मादिब्रह्मस्वरूपरूपिणि मूकाम्बिका नमः ओपादिब्रह्मस्वरूपकालिरूपिणि मूकाम्बिका नमः ॐ परब्रह्म मूकाम्बिका नमः ॐ परब्रह्मरूपिणि मूकाम्बिका नमः ॐ परब्रह्मकालिरूपिणि मूकाम्बिका नमः क्तिमूकाम्बिका नमः ॐ मादिपराशक्तिरूपे मूकाम्बिका नमः ॐ माधिपराशक्तिकालिरूपिणि मूकाम्बिका नमः शङ्कर इष्टदेवता मूकाम्बिका नमः ॐ शङ्कर इष्टदेवता कालिरूपिणि मूकाम्बिका नमः ॐ मादिशङ्करस्वरूपे मूकाम्बिका नमः ॐ मादिशङ्करकालिरूपिणि मूकाम्बिका नमः ॐ मादिशङ्कर मूकाम्बिका नमः ॐ आदिशङ्करकृपाकरिमूकाम्बिका नमः ॐ आदिशङ्करकृपाकटाक्षरूपिणी मूकाम्बिका नमः ॐ आदिबालमूकाम्बिका नमः ॐ आदिबालरूपिणी मूकाम्बिका नमः लकालिरूपिणि मूकाम्बिका नमः ॐ अनन्तवैष्णविमूकाम्बिका नमः ॐ अनन्तवैष्णवीरूपे मूकाम्बिका नमः ॐ अनन्तवैष्णविकालिरूपे मूकाम्बिका नमः ॐ कौमारिमूकाम्बिका नमः ॐ कौमारिरूपिणी मूकाम्बिका नमः ॐ कौमारिकालीरूपिणी मूकाम्बिका नमः ॐ परायीमूकाम्बिका नमः ओम बरागी रूपे े मूकांबि नमः ओम लक्ष्मी मूकांबिके नम नमः मूकांबिका लक्ष्मी ओं लक्ष्मीनारायणी मूकांबिका ओम शिव स्वरूपे मूकांबिका नमः ॐ शिवशक्तिमूगाम्बिका नमः ॐ पार्वतीरूपिणि मूकाम्बिका नमः ॐ गङ्गारूपिणि मूकाम्बिका नमः ॐ कावेरीरूपिणि मूकाम्बिका नमः ॐ गोदावरीरूपिणि मूगाम्बिका नमः ॐ सौन्दर्यलहरिपिणि मूगाम्बिका नमः ॐ स्वरूपे मूगाम्बिका नमः ॐ स्वरूपे मूगाम्बिका नमः ॐ अमृतस्वरूपिणि मूगाम्बिका नमः ॐ मूकाम्बिका नमः ॐ प्रणवशक्तिमूकाम्बिका नमः ॐ प्रणवमहाशक्तिमूकाम्बिका नमः ॐ योगशक्तिमूकाम्बिका नमः ॐ योगमहाकालीमूकाम्बिका नमः ॐ मूगाम्बिका नमः ॐ मूगाम्बिका नमः ॐ मूगाम्बिका नमः ॐ नवनार मूगाम्बिका नमः ॐ श्रीचक्रमूकाम्बिका नमः ॐ अष्टसित्तु मूगाम्बिगा नमः ॐ मेरुरूपिणि मूगाम्बिगा नमः ॐ बिन्दुरूपिणि मूगाम्बिगा नमः ॐ ललितामेरुकाणि मूगाम्बिगा नमः ॐ सकलकार्यसित्तुस्वरूपे मूगाम्बिका नमः ॐ ङ्गमुद्रारूपिणि मूगाम्बिका नमः ॐ चक्रमुत्रास्वरूपिणि मूगाम्बिका नमः ॐ कोडिमुत्रा मूगाम्बिका नमः ॐ सिंहवागनरूपे मूगाम्बिका नमः ॐ कोल्लूस्तावनमूकाम्बिका नमः ॐ कोल्लूस्थापिते मूकाम्बिगा नमः ॐ आदिशङ्कर इष्टदेवशक्तिमूकाम्बिका नमः ॐ आदिशङ्कर ज्ञानस्वरूपिणि मूकाम्बिका नमः ॐ मादियन्तमोनरूपिणि मादि मूकाम्बिका नमः ॐ ज्ञानज्योतिमूकाम्बिगा नमः ॐ ज्ञान अग्निमूकाम्बिगा नमः ॐ ज्ञानमूत्ररूपिणि मूकाम्बिका नमः ॐ शङ्करदयाबरिमूकाम्बिगा नमः वनदुर्गारूपिणि मूकाम्बिका नमः ॐ शूरिनि दुर्गारूपिणि मूगाम्बिका नमः ॐ जतेवतो दुर्गारूपिणि मूगाम्बिगा नमः ॐ शान्तिदुर्गारूपिणि मूगाम्बिका नमः ॐ सबरिदुर्गारूपिणि मूगाम्बिका नमः ॐ ज्वालदुर्गारूपिणि मूगाम्बिका नमः ॐ लवणदुर्गारूपिणि मूगाम्बिका नमः ॐ दीपदुर्कारूपिणि मूगाम्बिका नमः ॐ असुरि जयसरस्वतीदुर्गारूपिणि मूकाम्बिका नमः